ओम श्री गणेशाय नमः। अथ श्री शिवरक्षास्तोत्रम् विनियोगः। ओम अस्य श्री शिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिव प्रीत्यर्थं शिवरक्षास्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां श्रुतिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री महादेवस्तोत्रम् रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं
त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शर्वं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरोमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री महादेव स्तोत्रम्
रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेशिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितं अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी
कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां श्रुतिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री महादेवस्तोत्रम् रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा
दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां श्रुतिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री महादेवस्तोत्रम् रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय
सर्वांगाय प्रमाथिने तथा रुद्राणी पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यंबकाय हराय च क्रोधनाय नृसंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शरवं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शीर्षा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरोमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः
एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री महादेवस्तोत्रम्। रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिरमुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं
भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितां नमामि सर्वलोकस्थां व्रजामि शरणं शिवां। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। अथ श्री महादेवस्तोत्रम्। रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपरदिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पूष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः। वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरं
ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां श्रुतिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरोमहेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री महादेवस्तोत्रम् रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे
देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णेषिणेषु वक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शीर्षा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यं मकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणं घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः
श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृकं हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तं शरणागतवत्सलः उरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्ष्यां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् अथ श्री महादेवस्तोत्रम् रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्ष्णे वरदाय च तृष्णे पोष्णे दशभिदे देवानामधिपाय च क्षेम्याय हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रंहसे उष्णे शिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्योग्राय पतये दिशां पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृकभक्ताय सैन्यान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय नृसिंहाय मृत्यवे बाहुशालिने दण्डिने दृप्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दष्ट्रिणे पिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं शर्वं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विस्यग्दङ्गं वृषध्वजं उग्रं स्थाणुं शिवं घोरं शरवं गौरीशमीश्वरं शितिकण्ठमजं शुभ्रं पृथुं विधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपमुमापतिं प्रणम्य शिरसा देवं नागाङ्गदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनमीश्वरं निस्त्रैगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणम्य प्राञ्जलिः शरवं
प्रयामि शरणं हरं निष्कलं निर्मलं नित्यमकारणमलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यात्मचिन्तकाः योगेशं तत्त्वमार्गस्थाः कैवल्यपदमक्षरं यं विदुः सङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् अस्त्रिजद्यस्तु भूतादीन् सप्तलोकान् सतानतान् स्थितः सत्योपरिस्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवम्।